ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫ್ರೂಡ್ ಎಂಟ್ ಸ್ಪಿರಿಚಾಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಜೈ ಶ್ರೀರಾಮ್ ಜೈ ಹನುಮಾನ್ ಸ್ನೇಹಿತರೆ ಮಾಘ ಮಾಸದ ಮಂಗಳವಾರ ನಾನು ಶ್ರೀ ಹನುಮತ್ ಕವಚವನ್ನು ಹೇಳ್ಕೊಡಕ್ಕೊಂತೀನಿ ಈ ಸ್ತೋತ್ರವನ್ನು ಪಠಿಸುವವರಿಗೆ ಶಕ್ತಿ ಧೈರ್ಯ ಆರೋಗ್ಯ ಆಯುಷ್ಯ ಯಶಸ್ಸು ಎಲ್ಲವೂ ಸಿಗುತ್ತಂತ ಅಷ್ಟು ಅದ್ಭುತವಾಗಿರುವಂಥ ಈ ಸ್ತೋತ್ರವನ್ನು ನೀವು ತಪ್ಪದೆ ಎಲ್ಲರೂ ಹೇಳಿಕೊಂಡು ಆ ಹನುಮಂತನ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗ್ರೆ ಸ್ನೇಹಿತರೆ ಬರೀ ಹನುಮತ್ ಕವಚ ಯಾವ ಥರ ಐತಂತ ಈಗ अथ श्रीहनुमन्तकवचस्तोत्रम् अश्र श्रीहनुमत्कवचस्तोत्रमहामन्त्रस्य वसिष्ठषिः अनुष्टप्छन्दः श्रीहनुमान्देवता मारुतात्मज इति बीजम् अञ्जनासु मूर्ति शक्तिः वायुपुत्र इति कीलकम् हनुमत्प्रसादसिद्ध्यर्थे जपे विनियोगः उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायः आदाय तेनैव ददाः लङ्कां नमामितं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमताम् वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उदारभुजविक्रमं। उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं धूर्भ्याम् कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने पादौ आयुसुतः पातु रामदूतस्तदङ्गुली गुल्फौ हरीश्वरः पातु जङ्गे चार्णावलङ्घनः जानुनी मारुति जगन्तु जगज्जितः आञ्जनेयकटिं पातु नाभि सौमित्रीजीवनः उदरं पातु ऋगेहि हृदयं च महाबलः वालायुधपातु पातु, चा महा वाला पातु स्तनौ चामितविक्रमः श्वौ जितेन्द्रियः पातु बाहू सुग्रीवमन्त्रकृत् करावक्षजी पातु हनुमाञ्च तदं गुलियी पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्तृप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वधा कामरूपे मे पालं वज्रणकोवतु शिरो मे पातु सततं जानकीशुकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकळेभरम् माम्न्यी पातु सर्वज्ञ पातु रात्रौ महायशः विवस्वधन्ते विवस्वधन्तेवासी च सन्ध्येयोः पातु सर्वथां ब्रह्मादिदेवता दत्तवरः पातु निरन्तरं य इदं कवचं नित्यं पटेच्छ शृणुयान्हरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखदम् इति निगदितवाक्यरुत्थतुभ्यं सकलमपि स्वयमाञ्जनीयरुत्थम् अपि निजजनरक्षणैकदीक्षो वशगतदीयमहानुप्रभावः इति श्रीहनुमत्कवचं सम्पूर्णं श्रीकृष्णार्पणमस्तु ನೋಡಿದ್ರಲ್ಲ ಸ್ನೇಹಿತರೆ ಶ್ರೀ ಹನುಮತ್ ಕವಚ ಎಷ್ಟು ಚೆಂದಿತ್ತಂತ ನೀವು ಹೇಳಿ ಅಥವಾ ಕೇಳಿ ಆ ಭಗವಂತನ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗ್ರಿ ನಿಮ್ಮ ಇಷ್ಟಾರ್ಥಗಳೆಲ್ಲ ಸಿದ್ಧಿ ಆಗುತ್ತವೆ ಆರೋಗ್ಯ ಆಯುಷ್ಯ ಶಕ್ತಿ ಬುದ್ಧಿ ಬಲ ಎಲ್ಲವನ್ನೂ ಕೊಡುವಂಥ ಹನುಮಂತ ನಿಮಗೂ ಎಲ್ಲವನ್ನು ಕೊಡ್ತಾನೆ ಥ್ಯಾಂಕ್ಸ್ ಫಾರ್ ವಾಚಿಂಗ್ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಶ್ರೀ ಕೃಷ್ಣ